महिं नः पारन्ते परमविदुषो यदसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः तथा वाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा रतव्यावृत्त्यायं चकितमविधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचा परममृतं निर्मितवतः स्तव ब्रह्मन् किं वा कपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदयरक्षा प्रलयकृत् त्रयीवस्तो व्यस्तं त्रिशिषु गुणभिन्नासु तनुषु अभाव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधतैहैके जडधियः किमिह किं काय स खलु किमुपाय त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयववन्तोऽपि जगतां मधेष्ठातारं किं भवविधिरनावृत्य भवति अनीशो वा कुर्यो भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसञ्छेदतैमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रुजुकुटिलनाना पथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णवदिव महोक्ष खट्वाङ्गं परशुरजिनं भस्मफणिनं कपालं चेति तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं दधति च भवद्रूप्रणिहितां न हि त्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मतैव स्तुवन्दिन्घ्रेमि त्वां न खलु ननु दृष्टा मुखरिता तवैश्वर्यं यत्ना यदुपरि विरिञ्चो हरिरथः परिच्छेतुं यातावनलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्तेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापादं त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहु न वृतरनकण्डूपरवशाम् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवे स्फूर्जितमिदम् अमोष्य त्वत्सेवा
समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयत अलाभ्यापातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वयि आसीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्नो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयो न कस्याप्युन्नत्यै भवति शिरसा त्वय्यवनति अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्ध्यार्थानेव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखः स पश्यन्निषत्त्वमितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वसिषुपत्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्य भुजपरिखरोग्नग्रगहणं मुहूर्द्योर्दोस्तन्या यणिभृतजटाताडितटिता जगद्रक्षायै त्वं नटसि ननु वामैव विभूता विदव्यापितारा गणगुणितफेनोदमरुचि प्रवाहो वाराम्यः वृषतलभो दृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमित्यनेनैवोनेयं धृतमहिमदिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रताङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति दिधाक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेय क्रीड्यन्तो न खलु परतन्त्रः प्रबुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयो यदेकोनेतस्मिन् निजमुदहर नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतो सुप्ते जाग्रत्वमसि फलयोगे कृतुमता स्वकर्म प्रध्वस्तं फलति पुरुषाराधनं विते ततस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानः प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्म सुजनं क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृतां नृषीणामार्तिज्यं शरणद सदस्यः सुरगणः क्रतुवृषस्त्वत्तः क्रतुफलविधानाव्यसनिनो ध्रुवं कर्तु श्रद्धा विधुरमभिचाराय हिमखः प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतां निरमैषु मृष्यस्य वपुषा धनुष्पाणेयार्तं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्यासंशा धृतधनुषमहनाय तृणवत् पुरप्लुष्टं दृष्ट्वा
पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना तवैति त्वामत्या बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचरा चिताभस्मालेपः त्रगपि निकरोति परिकरः अमङ्गल्यं शीलं तव भवतु नामैव अखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यर्चित्ते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्यानादं हृदैव निमज्यामृतमये तदत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवस्त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्त्वं त्वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वित्रिस्त्रिभुवनमथो त्रीणपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्ण विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धाणमणुभिः समस्तं व्यस्तं त्वं शरणदगृणात्योमिति पदम् भव शैवो रुद्रः पशुपतिरथोग्रः सह महांस्तथा भीमेशानां विधियदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रविहितनमस्योऽस्मि भवते नमो निर्दिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहेष्ठाय च नमः नमो बलशिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहुलरजसे विश्ववोपत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः त्रिषु परिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वतृद्धिः इति चकितं मन्दीकृत्य मां भक्तिराधा वरदचरणोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्ति लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चिते अस्येन्दुमौले ग्रथिगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमकुलवृत्ते स्तोत्रमेतच्चकार अहर्हर नवद्यं धुर्जटे स्तोत्रमेतत् पठति परं भक्त्या शुद्धचित्त पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरा नापरो मन्त्रो नास्ति तत्त्वं गुरोः परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रिया महिम्नः
तव पाठस्य कलां नार्हन्ति षोडशी कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्टेवास्य रोषा स्तवनमिदं कार्षी दिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदं मोहं पुष्पदन्तप्रणीतम् आस्माप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वर वर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदा शिवः तव तत्त्वं न जानामि प्रियदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठे नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः।